मंत्रस्य मेरुपृष्ठैः तलन्धन्नः कुर्मो देवता पृथ्वी त्वयावृता लोका देवी त्वं विष्णुनायका पंचधारे मां देवी पवित्रं कुरु चासनं शिखास्पर्शः ऊर्ध्वकेशी विरूपाक्षी वांससौरितभोजने तिष्ठदेवी कामत्ये चामुण्डे चापराजिते तीक्ष्णौषमहाकाय कल्पान्तदहनोपम भैरवाय नमस्तुभ्यमनुज्ञां दातुमर्हसि गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः श्रीमङ्गलमूर्तये नमो नमः दीपं प्रज्वाल्य हस्ते गन्धाक्षपुष्पञ्जालाय स्वस्तिमङ्गलमन्त्रान् पठेयुः हरिः ॐ मा नो भद्राः असन्नप्रायुगो रक्षितारो दिवे दिवे देवानां भद्रासुमतरजो यतां देवानां गुमरातिरविनो निवर्ततां मा देवानां सख्यमुपसे देवानायो प्रतिरन्तु जीवसे तां पुष्पयामि विदाहुमहे भयं भगं मित्रमदितिं दक्षं श्रीराम अक्षमणं परुणं सोमं श्रिया सरस्वती नः मयस्करत्तन्नो पातो मयो भुवातु रेखदन् तन्माता पृथिवी तत्पिता तद्ग्रावाणः सोमसुतो मयो भुवस्तस्मिन् शृणोतां दक्ष्ण्याजुवां मातमीशानम् धियाञ्जिन्वमवसे होमहे पयं पूखानो यथा प्रेरसामसुहृदे रक्षिता पायुरर्थः स्वस्ताये स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रेतस्वामरुतः वृष्टिमातरः वानोऽपि लभे भुजगमयः अग्निर्जह्वामनवः सूरवृक्षसोऽप्युद्वैनो देवाः अवसादमन्यः भद्रां कर्णेभिः शृणुयाम देव भद्रां पश्येमाक्षभिर्यजत्राः श्रीरैरङ्गैस्तुष्टुवागुंसस्तनो विद्यासेमहि देवैतान् शतमिन्नो शरदो कान्तिदेवाचक्रानश्चक्राचरसन्तनूनां पुत्रासो मित्रपितरो भवन्ति मानो मध्यारीरिकता युगान्तो अविदग्धो रवितिरन्तरिक्षमदितिर्माता सविता विश्वे देवा अदितिः पञ्चगणा अदितिश्चातमदितिश्चन्द्वं शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वत्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव यतो यतः समीहसे ततो नो अभयं कुरु पूर्वपदाभ्यो भयान्नः वसुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः।
कैकदन्तश्च कपिलो गजकर्णकः वेद्यारम्भे वारेकप्रवेशे निर्गमे तथा संग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीष्टिदासुनित्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नास्ति काममङ्गलम् येषां प्रदिष्टो भगवान् तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गिरिं स्मरामि लाभस्तेषां जयस्तेषां पुरस्तेषां पराजय येषाम् इन्दिवरस्यामो हृदयस्त्वजनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्भवानी चिरमतिर्मम अनन्यां चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्ययुक्तानां योगक्षेमं वहाम्यहम् सुमतेः सकलकल्याणं भाजनं यत्र जायते पुरुषं प्रमदं नित्यं व्रजामि शरणं हरिं विश्वे सम्मानवं गद्यं गण्डपाणिं सभैरवम् गुहां गङ्गां भवानीं मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये सिद्धिबुद्धिरहिताय श्रीमन्महागणाधिपतये नमः मङ्गलपाठार्थे पुष्पाक्षरान् समर्पयामि नमस्करोमि अथ सङ्कल्पः हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत् ओं विष्णुर्विष्णुर्विष्णुः तिरिः विष्णु तथा पारो नक्षत्रं विष्णुरेव च योगश्च करणश्चैव सर्वं विष्णुमयं जगत् श्रीमद्भगवतो महापुराणपुरुषोत्तमस्य विष्णोराज्ञया प्रवर्तमानस्य सकलजगत्सृष्टिकारिणो ब्रह्मणो द्वितीयपरार्धे श्रीश्वेतपराकल्पे वैवस्वतामनुमन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भूर्लोके भारतखण्डे भरतवर्षे नेमुनिना संरक्षिते नेपालदेशे नेपालराष्ट्रस्य बागमतीप्रदेशान्तर्गत कावरेपुलाञ्चलजनपदे पनौतीनगरे श्रीखण्डपुरक्षेत्रे श्रीभगवत्याः विन्ध्यवासिन्याः श्रीखण्डेश्वरसाम्ब सदाशिवस्य श्रीविन्ध्यवासिन्याध्यात्मिकप्रतिष्ठानपरिसरे प्रभवादि षष्टि संवत्सराणान्तर्गत कालयुक्तनाम कुसुम संवत्सरे श्रीसूर्ये उत्तरायणे मासानामासोत्तमे मासे उत्तममासे सौरेण चान्द्रेण च माघमासे माघमासस्य शुक्लपक्षान्तर्गततेह पञ्चम्यां स्वपुण्यतिथौ वासरावासरोऽस्तु सुवासरे चन्द्रवासरान्तायां रेवती नक्षत्रे शुभयोगे शुभकरणे मीनराशिस्थिते चन्द्रमसि मकरराशिस्थिते श्रीसूर्ये वृषराशिस्थिते देवराजगुणविशेषेषु ग्रहेषु यथायतं शुभस्थानस्थेषु सत्स्वेवं ग्रहगणगुणविशेषेण विशिष्टायां शुभपुण्येभवत्येहगोत्रः त्रिगोत्रोत्पन्नः अर्चनानुष्यावास्त्वति त्रिपुरव्रान्तशुक्लयजुर्वेदमाध्यात्मिकीयशाखाध्यायी महेन्द्रनाम सर्वाहं मम सकलविद्यार्थिनः तथा समप्रतिष्ठानपरिवारस्य च प्रतिनिधिभूतोऽहं मम अद्य दिवसे दीपकलशगणेश पूजनपूर्वकं विशेषतः वसन्तपञ्चम्याः श्रीपञ्चम्याः शुभावसरे वागाधिष्ठात्रीं देवीं भगवतीं सरस्वतीं यथालब्धोपचारैः पूजनम् अहं करिष्ये वयं करिष्यामहे ॐ जज्जागतो दूरं दैवैकं तदुत्ततथैवैके दूरं नमः ज्योतिरां ज्योतिरेकं मन्ये मनः संकल्पसिद्धिरस्तु अस्तु संकल्पसिद्धिः तत्रादौ दीपपूजनम्
ओम मा पृष्ठो दिवि पृष्ठो अग्निः पृथिव्यां भूर्भुवः स्वः प्रत्यक्षकर्मसाक्षिणे दीपस्तनारायणाय नमः सर्वोपचारार्थपुष्पाणि समर्पयामि ओं नमो स्फुरन्ताय सहस्रमूर्तये शिशिरौर्वाहवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटिधारिणे नमः नमः कमलनाभाय नमस्ते गदसायिने नमस्ते केशवानन्द वासुनाद्वासुदेवस्य वासुदं भुवनत्रयं सर्वभूतैः शुभं भवतु कल्याणमारोग्यं सुखं वदात्मज्योतिप्रकाशाय दीपज्योतिः दीपस्तनारायणाय नमो नमः ततः कलशपूजनमो तत्वाजामि ब्रह्मणा वन्दनानस्तनास्ते यजमानो भगिभिः भूर्भुवः स्वः साङ्गाय सपरिवाराय सायुधाय सपत्तिकाय आवृतसहिताय कलहस्तवनाद्यावाह्यदेवताभ्यो नमः सूर्यादिनवग्रहेभ्यो नमः ईश्वरादिदेवेभ्यो नमः अग्न्यादिप्रत्यदिदेवेभ्यो नमः दुर्गादिष्टवशुभ्यो नमः धात्रादिदातृत्येभ्यो नमः वीरभद्रादिकारसुदेभ्यो नमः गौड्यादिशोषमात्रिकाभ्यो नमः आवाहादिसप्तमरुभ्यो नमः विनायकब्रह्मविष्णुरुद्रात्मनस्पतिभ्यो नमः सर्वेभ्यः कलशस्थितेभ्यः पूर्णाद्यावाहिदेवताभ्यो नमो नमः वाहनमासनं पार्थिमर्गमाचन्द्राचन्द्रलेपनबन्धापुष्पाणि समर्पयामि ततः पूजनम् ओं पूर्वे ऋग्वेदाय नमः दक्षिणे ऋग्वेदाय नमः पश्चिमे सामवेदाय नमः उत्तरे अथर्ववेदाय नमः कलशमध्ये पांपतये वरुणाय नमः गायत्र्यादिभ्यो नमः इति समभ्यर्च्य अनामिकया कलशं स्पृष्ट्वाभिमन्त्रेदुं कलशस्य मुखे विष्णुः कण्ठे रुद्रसमाश्रितः मध्ये तस्यच्युतो ब्रह्मा मध्ये मातृगणाः स्मृताः सप्तदैवासन्दरा ऋग्वेदो सामवेदे सर्वणाङ्गैस्वसहितं सर्वे कलशन्तु समाहिताः अत्र गायत्री सावित्री शान्ति पुष्टिके यथायां यजमानस्य दैत्यक्षयकारकाः गङ्गे चैमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी ब्रह्माण्डोदरतीर्थानि कलशतीर्थानि तेन वेदेन सत्येन मे देव तीर्थं देहि ततः प्रार्थयेतों देवदानवसंवादे मध्यमाने महोदलोत्पन्नोऽसि तदा कुम्भविद्धेदो विष्णुना स्वयं देवाः सर्वे द्वैस्थिताः द्वैतिष्ठन्ति भूतानि द्वैप्राणाः प्रतिष्ठिताः शिवः स्वयं तमेवासि विष्णुत्वं च प्रजापति वैश्वदेवाः वैत्रिकाः द्वैतिष्ठन्ति सर्वे यतः कामवप्रदाः तत्प्रसादादिमं पूजां कर्तुमीहे जलोद्भवसान्निध्यं गुरुदेवेश प्रसन्नो नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराय सुमङ्गलाय जलाधिनाथाय नमो नमस्ते भूर्भुवः स्वः कलशस्तरुणाद्यावाहिदेवताभ्यो नमः प्रार्थनादिमन्त्रोष्पाञ्जलिं समर्पयामि अतः गणपतिपूजनं तत्रादौ ध्यानम् ॐ मा नमो गणेभ्यो गणपतिस्तवो नमो नमो भ्रातेभ्यो वृक्षेभ्यो विश्वपतिस्तवो नमो नमो विरूपेभ्यो स्वरूपेभ्यस्तवो नमो नमः ॐ मा आयङ्गौः विश्वन्नमीदसदन्मातरं पुरः पितरं च प्रयं स्वः भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः ध्यानार्थिपुष्पं समर्पयामि आसनार्थिपुष्पं समर्पयामि पादयोः पाद्यजलं समर्पयामि हस्तयोः अर्घ्यजलं समर्पयामि मुखे आचमनीयं सर्वाङ्गे शुष्णानि अङ्गलं समर्पयामि पञ्चामृतस्नानं पञ्चनद्याः स्नानान्ति शुद्धोदकस्नानं समर्पयामि ततः गन्धानुलेपनम् ॐ पुष्पाणि समर्पयामि गणपतये नमः ततः प्रार्थयेतों मा गजाननं कपेशयं भूषणकारुभक्षणम् उमास्तुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजं देवी प्रपन्नाति हरे प्रसीद प्रसीद मातरे जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम्
तत्रादौ ध्यानम् ॐ या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषदाढ्यापः भूर्भुवः स्वः वागाधिष्ठात्रे सरस्वत्यै नमः ध्यानं ध्यानाधिपुष्पं समर्पयामि तदासनम् ॐ मानेकरत्नसंयुक्तं नानामणिगणान्वितं कार्थस्वरमयं दिव्यं हासनं प्रतिगृह्यताम् भगवते शारदाय वागाधिष्ठात्र्यै नमः आसनाधिपुष्पं समर्पयामि पाद्यम् ॐ एकाभागस्य भूतामत्रिपाद्यामृतम् पादयोः पाद्यजलं समर्पयामि ततः हस्तयोः अर्घ्यम् ॐ त्रिपादोदवाकुन्दे पूर्वतः भवन्पुनः ततोक्तिर्वान् तत्रामशासनानसने हस्तयोः अर्घ्यजलं समर्पयामि भगवते वागाधिष्ठात्रे शारदायै नमः ततः मुख्याचमनीयम् ॐ तस्मात् प्रतिज्ञात् सर्वभूताः सम्भृतं प्रैतदाख्यं मा वसोस्तास्त्रेपाय व्यानारण्य मुख्याचमनीयं जलं समर्पयामि ततः सर्वान् विष्णानीयम् ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुकावेरी जलेऽस्मिन् सन्निधिं स्नानार्थं प्रतिगृह्यतां भूर्भुवः स्वः भगवते वागाधिष्ठात्रे शारदायै नमः सर्वान् विष्णानीयं जलं समर्पयामि ततः पञ्चामृतस्नानम् ॐ मा पञ्चनद्यः सरस्वतीमपि यन्ति तत्रोतसा सरस्वती तु पञ्चधासो देशे भवत्सरितपञ्चामृतं मया नीतं पयोदनिकृतं मधु शर्करासमायुक्तं स्नानार्थं भूर्भुवः स्वः भगवत्यै वागाधिष्ठात्रे शारदायै नमः सर्वान् पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानात् शुद्धोदकस्नानम् ॐ मा शुद्धवालः भूर्भुवः स्वः भगवते पराम्बिकायै वागाधिष्ठात्रे शारदायै नमः पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि ततः वस्त्रम् ॐ मा सुजातो ज्योतिघातः सर्वभूतमा चतस्वः वासो अग्नेश्वरूपकं संवेशो विभावसो शीतवातो सुसन्त्राणं लज्जाया रक्षणं करं देहालङ्करणं वस्त्रमतश्चान्तिं प्रयच्छ मे वस्त्रं समर्पयामि भगवते वागाधिष्ठात्रे पराम्बिकायै शारदायै नमः वस्त्रान्ते उपवस्त्रार्थे पुष्पं समर्पयामि ॐ जुवाश्वासाः परिवीतागासौस्त्रेयान् भवति जायमानः तं धीरासः कवयं नयन्ति स्वाध्यो मनसा नैव यन्तः उपवस्त्रार्थे पुष्पं समर्पयामि वस्त्रोपवस्त्रान्ते आत्मनीयं जलं समर्पयामि ततः गन्धानुलेपनम् ॐ मा त्वां गन्धर्वाः गन्धं लेपयामि भगवती पराम्बिकायै वागाधिष्ठात्रे नमः गन्धान्त्यक्षतामक्षन्नमीमदन्त्यजप्रियाधोपद स्ववानभो प्राणविषयामति योजामिन्द्रते अक्षतां समर्पयामि अक्षतान्ते पुष्पाणि ॐ मा ओखलीः प्रसूवरीः अश्वा इव सुरिजरीर्तिरुदः पारैष्णवः माल्यादीनि सुगन्धीनि मालत्यादीनि वैष्णवो
मया हितानि पुष्पाणि पूजार्थं प्रतिनिधियतां भूर्भुवः स्वः। भगवते वागरिष्ठात्यै पराम्बिकायै शारदायै नमः। पुष्पाणि पुष्पमालान् समर्पय। पुष्पमालान्ते तुलसीदलमिदं विष्णुविसक्रमेते। तुलसीदलं समर्पय भगवते पराम्बिकाय वागरिष्ठात्यै नमः। ततः नैवेद्यं पुरतः संस्थाप्य पुष्पेणाच्छाद्य धूपम् ओम ब्राह्मणोऽस्य मुखमासीद्बाहुराजन्यः कृतः पूर्वोत्तरजनेयः विद्यापुत्रो अजायत भूतो बन्धाद्योतमहाग्रयस्तरदेवानां रूपोऽयं प्रतीयतां भूर्भुवः स्वभगवति पराम्बिकायै नमः। धूपमाग्रापयामि। ओम चंद्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रावायुसप्राणस्तमुखाग्नि प्रदायत गतवसमस्तमधिनायुतमया दीपं गृहाणदेवेश त्रैलोक्यं चिमिराभवं भूर्भुवः स्वः भगवते पराम्बिकायै वागरिष्ठात्यै नमः। यच्च दीपं दर्शयामि धूपदीपान्ते अस्तु वृक्षालनम् अस्तु वृक्षान्य नैवेद्यम् ओम मानाभ्यासीदन्तर्चतुं श्रेष्ठोच्चोः समवततावज्याम्भोरिताग्रोत्रातभालोकान् नैवेद्यं निवेदयामि। नैवेद्यान्त ध्यानं ध्यानान्त पंचक्रासमुद्रां प्रदर्शयामि। ओम प्राणाय स्वाहा अपानाय स्वाहा ध्यानाय स्वाहा समानाय स्वाहा गानाय स्वाहा मध्ये मध्ये पानीयमाचमनीयं जलं समर्पयामि। उत्तराभूषणं समर्पयामि। कलुवर्धनाते चन्दनहोमं सुनाते कलुवर्धनाते चन्दनं समर्पयामि। ततः ऋतुफलम् ओम मायाः वरेण्यजामलापुष्पाया संस्वेहि बृहस्पतिवसूतात्मानो मुञ्चन्त्वकुं भूर्भुवः स्वः भगवते पराम्बिकायै वागरिष्ठात्यै शारदायै नमः। ऋतुफलादिपुष्पं समर्पयामि। यदुफलान्यमं शुद्ध्यातेलादिपुंसहितं ताम्बूलादिकं समर्पयामि। ततः पूजा साधुनाथे दशदक्षमस्कारान् समर्पयामि भगवत्यै पराम्बिकायै नमो नमः। प्रदक्षिणमस्कारान् समर्पयामि। ओम सप्तास्यासन् भवेदवस्त्रैः जन्तव्यं तन्वानाभरणं पूर्णं पशों नमस्कारान् समर्पयामि भगवत्यै पराम्बिकायै नमः। धारार्तिक्यम् वर्तते नमः इदं हविः प्रजननं मे अस्तु तस्मीदं सर्वं सुखये ददां बहुलां मे धरत्वन्नं पयोरेतो अस्मान् ॐ कर्पूरगौरवं
समर्पयामि यानि गाञ्जपामानि आरार्तिग्रहणमस्तु प्रक्षालनं मन्त्रपुष्पाञ्जलिः। हरि ओं मा यज्ञेन यज्ञमयजं तदेवासानि धर्माणि परमान्यासन्नाम् साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसेयसायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ विश्वरश्चक्षुरुतः विश्वतो मुखो विश्वतो बाहुरुतः विश्वरस्तात् अव्यानामति संवत्प्रयत्या वा भूमि तनयन्त्येव हेतः। ॐ रविरुद्रपितामहविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कजं मुनिवृन्दगणेन्द्रसमानयुतं तव नौमि सरस्वतीपादयुतं शशिशुद्धसुधामयुतं शरणं वरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वतीपादयुतं कनकाब्जविभूषितभूतिभवं भवभावविभासितवेण्यपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वतीपादयुगं भवसागरमथनभेदिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वतीपादयुगम् मतिहीनजनाश्रयपादमिदं सकलागमभासितवेण्यपदं प्रभुपरिपूरितविश्वमनेकभवं तव नौमि सरस्वतीपादयुगम् परिपूर्णमनोरथनामनिधिं परमार्थविचारकं
ब्रह्मनिष्ठा पुनः पुनः नानासुगन्धिपुष्पाणि यथा कालोपवनानि च पुष्पाञ्जलिर्मया दत्तं गृहाण परमेश्वर गृहाण जगदीश्वरी मन्त्रपुष्पाञ्जलिं समर्पयामि भगवत्यै वागाधिष्ठात्यै शारदायै पराम्बिकायै सरस्वत्यै नमो नमः। ततः पुस्तकस्थ सरस्वतीदेव्याः पूजनम्। पावकानः सरस्वती पाजेभिर्पाजिनीवति जगन्यं वष्टोधिया पशुः शुक्लां ब्रह्मविचाय साय परमा माद्यां जगद्व्यापिनी वीणापुस्तकधारिणीं अभयदां जाड्यान्धकारावहां हस्ते स्फाटिकमालिकां विदधती पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां विद्याप्रदां शारदां भूर्भुवः स्वः। पुस्तकस्था भगवत्यै पराम्बिकायै सरस्वत्यै वागाधिष्ठात्यै शारदायै नमः। सर्वोपचारादिगन्धात् पुष्पाञ्जलिप्रार्थनार्थे मन्त्रपुष्पाञ्जलिं समर्पयामि।